यजमानस्य सह कुटुम्बाणां शंस्ते धैर्यवीर्यविजयाभयवरदायुल्लारोग्य ऐश्वर्याणां मुक्तमष्टकाम्यार्थसिद्ध्यर्थं किञ्चित् मनोदृढार्थवाप्यार्थसिद्ध्यर्थं राजाङ्गत्वारे आनुकूल्यप्राप्तवाप्यार्थसिद्ध्यर्थं श्रीगुरुभ्यो प्राप्तवाप्यार्थसिद्ध्यर्थं सत्यनारायण देवताः वासुदेव अभिवृद्धिप्राप्तवाप्यार्थसिद्ध्यर्थं ॐ श्री सत्यनारायण नमः वरदाय नमः ॐ वासुदेवाय नमः सर्वासुनिलयाय नमः परवासुदेवाय नमः ॐ गोविन्दाय नमः ॐ मङ्गलाय नमः ॐ सर्वतोमुखाय नमः ॐ सर्वेश्वराय नमः ॐ प्राणदाय नमः ॐ जीविदाय नमः प्रभवे नमः प्रभवे नमः ॐ देवाय नमः देवादिदेवाय नमः ॐ अन्तर्भविष्य सत्यनारायणाय नमः ॐ परवासुदेवरूपाय नमः ॐ कृष्णाय नमः ॐ देवकीनन्दनाय नमः ॐ चतुर्वेद्याय नमः ॐ चतुर्वेदनायकाय नमः ॐ मङ्गलस्वरूपाय नमः स्वस्तिस्त्रियाय नमः ॐ श्रियपदे नमः ॐ पुरुषोत्तमाय नमः ॐ वेदान्तनारायणाय नवनीतकृष्णाय नमः। सेविச்சுக்கோங்க। कृष्णं वन्दे जगद्गुरुं कृष्णाय वासुदेवाय देवकीनन्दनाय सर्वजनसुकृत्प्राप्ताय नवनीतकृष्णाय नमः। सर्वं नवनीतमयं।